ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಶ್ರಾವಣ ಸಂಕಷ್ಟಿಯ ಈ ದಿನ ನಾವು ಅಪರೂಪಕ್ಕೆ ಸಿಗುವ ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ಗಣೇಶ ದಿವ್ಯದುರ್ಗ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಶ್ರೀ ಪದ್ಮಪುರಾಣದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು ಈಶ್ವರ ದೇವರೇ ಹೇಳಿರುವುದು. ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ ಹಾಗೂ ಸಂಜೆ ತಲಾ 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಸಹಸ್ರ ಅಂದರೆ 1000 ಗಜದಾನ ಮಾಡಿದಷ್ಟೇ ಪುಣ್ಯ ಫಲ ಸಿಗ್ತದೆ. ಗಣೇಶಸ್ತವ ಸ್ತೋತ್ರವನ್ನು ಕೇಳಿದ ಫಲ ಸಿಗ್ತದೆ. 1000 ಕಲ್ಪಗಳವರೆಗೆ ಶಿವಲೋಕದಲ್ಲಿ ವಾಸಿಸುವ ಭಾಗ್ಯ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ಒಂದು ಕಲ್ಪ ಅಂದರೆ 4 ಯುಗಗಳು. ಅಂದರೆ ಒಂದು ಸತ್ಯಯುಗ, ಒಂದು ತ್ರೇತಾಯುಗ, ಒಂದು ದ್ವಾಪರ ಯುಗ ಮತ್ತು ಒಂದು ಕಲಿಯುಗ ಮುಗ್ದಾಗ ಅದನ್ನು ಒಂದು ಕಲ್ಪ ಅಂತ ಕರೀತಾರೆ. 1000 ಶಿವಲಿಂಗವನ್ನು ದಾನ ಮಾಡಿದ ಪುಣ್ಯ ಫಲ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ ಮತ್ತು 100 ಭೂದಾನ ಮಾಡಿದ ಫಲವೂ ಸಿಗ್ತದೆ. ಗೋದಾನದ ಬಗ್ಗೆ ನಾವೆಲ್ಲರೂ ಕೇಳಿದ್ದೇವೆ, ಆದರೆ ಗಜದಾನದ ಬಗ್ಗೆ ತುಂಬ ಜನರಿಗೆ ಗೊತ್ತಿಲ್ಲ. ನಾನು ಕೂಡ ತುಂಬ ಹುಡುಕಿದ ನಂತರ ಗಜದಾನದ ಬಗ್ಗೆ ಸ್ವಲ್ಪ ಮಾಹಿತಿ ಸಿಕ್ಕಿದೆ, ಅದನ್ನು ನಿಮಗೆ ಹೇಳ್ತೇನೆ. ಸಾಮಾನ್ಯವಾಗಿ ಗಜದಾನವನ್ನು ಮಠಕ್ಕೆ ಅಥವಾ ದೊಡ್ಡ ದೇವಸ್ಥಾನಗಳಿಗೆ ಮಾಡ್ತಾರೆ. ಗಜ ಲಕ್ಷ್ಮೀದೇವಿಯ ಶಕ್ತಿಯನ್ನು ತೋರಿಸ್ತದೆ. ಹಾಗಾಗಿ ಗಜದಾನ ಮಾಡೋದ್ರಿಂದ ಮನೆಯಲ್ಲಿ ಹಣಕಾಸಿನ ಸಮಸ್ಯೆ ಇದ್ದರೆ ಅದು ಪರಿಹಾರವಾಗ್ತದೆ ಮತ್ತು ಲಕ್ಷ್ಮೀ ತಾಯಿಯ ಕೃಪೆಯಿಂದ ಧನಪ್ರಾಪ್ತಿಯೂ ಆಗ್ತದೆ. ಗಜದಾನ ಮಾಡುವುದು ಎಲ್ಲರಿಂದಲೂ ಸಾಧ್ಯವಿಲ್ಲ. ಹಾಗಾಗಿ ಕೆಲವರು ಬೆಳ್ಳಿಯ ಗಜವನ್ನು ದಾನ ಮಾಡ್ತಾರೆ. ಇದು ಗಜದಾನ ಮಾಡೋದ್ರಿಂದ ಸಿಗುವ ಫಲಗಳು. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಶ್ರಾವಣ ಮಾಸದಲ್ಲಿ ಇನ್ನೂ ಎಷ್ಟು ಬುಧವಾರ ಉಳಿದಿದೆ ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ 1. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಚಂದ್ರ ಬೋಪಯ್ಯ. ಚಂದ್ರ ಅವರೇ, ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ ಹಾಗೂ ಸಂಜೆ ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಗಣೇಶ ದೇವರು ವಾಸಿಸುವ ಲೋಕದ ಹೆಸರೇನು? A Vaikuntha, B Kailasa, C Brahmaloka, D Goloka. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಗಣೇಶ ದಿವ್ಯದುರ್ಗ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ನಮಃ ಶಿವಾಯ, ಓಂ ಗಣೇಶಾಯ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ, ಲಿಂಗದಾನ ಸಹಸ್ರಾಣಿ ಪೃಥ್ವೀದಾನ ಶತಾನಿ ಚ, ಗಜದಾನ ಸಹಸ್ರಂ ಚ ಗಣೇಶಸ್ತವನಾತ್ ಫಲಂ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ, ಲಿಂಗದಾನ ಸಹಸ್ರಾಣಿ ಪೃಥ್ವೀದಾನ ಶತಾನಿ ಚ, ಗಜದಾನ ಸಹಸ್ರಂ ಚ ಗಣೇಶಸ್ತವನಾತ್ ಫಲಂ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ, ಲಿಂಗದಾನ ಸಹಸ್ರಾಣಿ ಪೃಥ್ವೀದಾನ ಶತಾನಿ ಚ, ಗಜದಾನ ಸಹಸ್ರಂ ಚ ಗಣೇಶಸ್ತವನಾತ್ ಫಲಂ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ, ಲಿಂಗದಾನ ಸಹಸ್ರಾಣಿ ಪೃಥ್ವೀದಾನ ಶತಾನಿ ಚ, ಗಜದಾನ ಸಹಸ್ರಂ ಚ ಗಣೇಶಸ್ತವನಾತ್ ಫಲಂ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ, ಲಿಂಗದಾನ ಸಹಸ್ರಾಣಿ ಪೃಥ್ವೀದಾನ ಶತಾನಿ ಚ, ಗಜದಾನ ಸಹಸ್ರಂ ಚ ಗಣೇಶಸ್ತವನಾತ್ ಫಲಂ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ, ಲಿಂಗದಾನ ಸಹಸ್ರಾಣಿ ಪೃಥ್ವೀದಾನ ಶತಾನಿ ಚ, ಗಜದಾನ ಸಹಸ್ರಂ ಚ ಗಣೇಶಸ್ತವನಾತ್ ಫಲಂ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ, ಲಿಂಗದಾನ ಸಹಸ್ರಾಣಿ ಪೃಥ್ವೀದಾನ ಶತಾನಿ ಚ, ಗಜದಾನ ಸಹಸ್ರಂ ಚ ಗಣೇಶಸ್ತವನಾತ್ ಫಲಂ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ, ಲಿಂಗದಾನ ಸಹಸ್ರಾಣಿ ಪೃಥ್ವೀದಾನ ಶತಾನಿ ಚ, ಗಜದಾನ ಸಹಸ್ರಂ ಚ ಗಣೇಶಸ್ತವನಾತ್ ಫಲಂ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्।